तो आवाज जा रही है। नियमितः पूर्वमस्माभिः यत्किमपि पाठितं तत्सर्वं भवद्भिः सम्यक्तया अधीतम्। तत्र अभ्यासः कृतः। यदा मम ध्वनिः श्रूयते तदा सूचना हम प्रदातव्या। हम श्रूयते। ये कह रहे हैं कि सुन, यहाँ से हम हट के अगर जो पीडीएफ में जाएं तो कट जाएंगे ना। नहीं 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 कटेंगे। देखिए, तु अत्र यत्किमपि लिखितमस्ति तत्सर्वं दृश्यते न वा दृश्यते। तत्र भवद्भिः सूचना प्रदातव्या यत् यत्र मम ध्वनिः श्रूयते न वा श्रूयते इति वक्तव्यम्। मम ध्वनिः श्रूयते, भवतां पार्श्वे मन्येऽहं सम्यक्तया गच्छति न वा गच्छति। यतोहि अस्माकीनां पार्श्वे कालाभावो विद्यते, तो एतादृशः विघ्नः। आम्, तु ध्वनिः श्रूयते तदा सूचना प्रदातव्या। श्रूयते ध्वनिः? अस्माकं ध्वनिः क्या? महोदय, नेटवर्क समस्या अस्ति किम्? नैव, भवतां ध्वनिः तु अत्र सम्यक् श्रूयते। तु तत्र अस्माभिः कवीनां विषये विचारितं। कवीनां गणनाप्रसङ्गे अस्माभिः यत्किमपि उक्तं तत्सर्वं मन्येऽहं भवद्भिः सम्यक्तया अभ्यसितं। तु तत्र अस्माभिः किम् उक्तं? तु तत्र अस्माभिः कवेः विषये विचारितं। किं विचारितं भो? तु एतेषां कालविषये विचारितं। यत् 50 इति तेषां काल ईशापूर्व। तत्र तथा च दक्षिणभारतीयाः सन्ति भाषाचार्याः। राजसिंहराज्ञः उदयनराज्यो वा एतेषां राजाश्रयः। अर्थात् राजसिंहराज्ञः उदयनराज्यो वा राजाश्रयः अनेन सम्प्राप्तः। ततश्च किं विचारितम् अस्माभिः? तु तत्र तिस्रः कृतयः उदयनकथामूलक स्वप्नवासो दत्तं प्रतिज्ञायोगन्धरायणम्। आम् इति ग्रन्थद् मम ध्वनिः श्रूयते इति ग्रन्थद्वयं तेन विरचितं सम्यक्। ततश्च महाभारतकथामूलकम् उरुभङ्गं दूतवाक्यं पञ्चरात्रं दूतघटोत्कचं कर्णभार मध्यम व्यायोग इति कृतयः तैः विरचिताः। ततश्च रामायणकथामूलकम् अभिषेकनाटकं प्रतिमानाटकं च। ततश्च भागवतमूलकं बालचरितं कल्पनामूलकम् अभिमार्गं चारुदत्तं च। मम ध्वनिः श्रूयते? आम् आम् आम्। आम्, सम्यक्। तु तत्र एतेषां कालविषये अस्माभिः किम् उक्तं? किम्? भाषस्य कालविषये अस्माभिः किम् उक्तम्? एतेषां कालनिर्धारणविषये अस्माभिः यत्किमपि उक्तं तत्सर्वं भवद्भिः वक्तव्यम्। किं भो? ध्वनिः गच्छति? ततश्च अस्माभिः किं विचारितव्यं? तु ततश्च अस्माभिः कालिदासस्य विषये विचारः कर्तव्यः। आम्, तु एषा पूर्वप्रथम शताब्दी इत्येतेषां कवि नाम कालः विद्यते, कालो विद्यते, है ना। एतेषाम् अपर नाम उपाधि वा दीपशिखा कविकुलगुरुः। प्रायः नैकेषु स्थलेषु दृश्यते कविकुलगुरुणा इदं विरचितं। तु कविकुलगुरुः इत्येतेषाम् उपाधिः। उपास्यः कः? तु उपास्य देवः शिवः। यतोहि समुपलभ्यते वागर्थाविव सम्पृक्तो वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ततश्च एतेषां भार्यायाः नाम किं? तु भार्यायाः नाम विद्योत्तमा।
श्वशुरः कः शारदानन्दः। ततश्च मित्र मित्रं कुमारदास। ततश्च एतेषां जन्मस्थली उज्जैन काश्मीर बंगाल महाराष्ट्र। नैकेषां मते तु बिहारप्रान्तेऽपि एतेषां जन्मस्थली विद्यते। ततश्च राजाश्रय तु चन्द्रगुप्त विक्रमादित्य इति धन्वन्तरिः क्षपणको अमरसिंह कुवेताल भट्ट घटकर्पर कालिदासाः ख्यातो वराह मिहिरो नृपतेः सभायाम रत्नानि वै वररुचिर्नवविक्रमस्य कृतयः न तु एतेषां कृतयः अधुना अस्माभिः विचार्यते तु ऋतुसंहारम् इति खण्डकाव्यं। ततश्च ऋतुसंहारम् इति खण्डकाव्यं सर्वादौ तैः विरचितं। ततः महाकाव्यं विद्यते कुमारसम्भवम् इति महाकाव्यं विद्यते। मालविकाग्निमित्रम् इति विरचितं विद्यते। रूपकं नाटकं वा विद्यते मालविकाग्निमित्रम्। ततश्च विक्रमोर्वशीयं विरचितम् इत्यपि नाटकं विद्यते। नाटकं विद्यते तु तत्र नाटके त्रोटक मध्ये अस्य गणना भवति। ततश्च मेघदूत खण्डकाव्यस्य रचना अनेन कृता। ततश्च रघुवंश इति नाम्ना ख्यातिख्यातं महाकाव्यमपि अनेन विरचितं। ततश्च अभिज्ञानशाकुन्तलम् इति नाटकम् अनेन विरचितम्। एतेषां प्रियछन्दसो विषये अस्माभिः विचारितं यत् जाति अनुष्टुप् वा एतेषां प्रियं छन्दः आसीत्। ततश्च अलङ्कारविषये विचारितं यत् उपमा अलङ्कारः एतेषाम् उपमा कालिदासस्य। अनेन विज्ञायते यत् उपमा अलङ्कारः एतेषां प्रियोऽलङ्कारः आसीत्। रीतिविषये साहित्य दर्पणग्रन्थे भवद्भिः तत् अवलोकनीयं। ततश्च गुणः प्रसादः रसशृङ्गारः किंवदन्ति संकेत विद्योतमा कुमारदास विक्रमादित्य भोज। ततश्च किं शूद्रकस्य कालविषये किं प्रवृत्तं तु प्रथम शताब्दी शापूर्व अन्य नाम सिमुख ततश्च एतेषां कृतयः मृच्छकटिकम् इति प्रकरणग्रन्थं पद्मप्रभृतिका इति भाण रीतिवैदर्भी रसशृङ्गार अश्वघोष एतेषामपि काल प्रथम शताब्दी ईस्वीय। अन्य नाम एतेषाम् अपर नाम सुवर्णाक्षी पुत्र बौद्धकवि। तथा च माता पिता सुवर्णाक्षी स्थान साकेत सारिपुत्र प्रकरण एवं सारिपुत्र प्रकरणानुसारम्। तथा च सौन्दरानन्द इति ग्रन्थानुसारमपि एतेषां स्थान साकेत इति। राजसमकालीन कनिष्क इति समकालीनः साम्। ततश्च कृतयः तु बुद्धचरितं सौन्दरनन्दम् इति महाकाव्यद्वयं सारिपुत्रप्रकरणम् इति प्रकरणग्रन्थं। ततश्च सूत्रालङ्कार पाली। ततश्च जातककथानां संग्रहः वज्रसूची जन्मना जातिव्यवस्था प्रक्षेपः। ततश्च महायानशब्दोत्पाद महायान संप्रदायम् आधारीकृत्य दार्शनिकग्रन्थाः अनेन विरचिताः। गाण्डीस्त्रोतग्रन्थः बुद्धस्तुतिः राष्ट्रपाल इति एकं गेयं नाटकम् एतेषां विद्यते। ततश्च यतोहि अस्माभिः इतः पूर्वमपि एतेषां कवीनां विषये पाठितुं तु तस्मादेव कारणात् शीघ्रतापूर्वकम् अस्माभिः पुनरावृत्तिः कार्यते। सम्यक् तु विशाखदत्त एतेषां काल किं तु चतुर्थशताब्दी। एतेषां पितामहः बटेश्वरदत्त पिता महाराजा पृथु भास्करदत्त। एतेषां जन्मस्थली बिहार बंगाल। तो राजाश्रयः तु स्वयं राजा। आम तु विशाखदत्त इति स्वयं राजा। कृतयः तु एतेषां कृतयः देवी चन्द्रगुप्तं राघवानन्दनाटकं मुद्रा राक्षसं च रीतिवैदर्भी तथा च गौडी। भारवी तु अतीव ख्यातिख्याताः कवयः भारवी। तु तत्र एतेषां कालविषये किं प्रथितं तु छठवीं शताब्दी उत्तरार्ध सप्तम शताब्दी का पूर्वार्ध। एतेषाम् अपरं नाम दामोदर आतपत्र इति उपाधिरूपेण स्वीक्रियते। आम् ततश्च पिता एतेषां पितुः नाम किं प्रायः परीक्षासु एतादृशः प्रश्नः समागच्छति। यदेतेषां पितुः नाम किं तु एतेषां पितुः नाम श्रीधर नारायण स्वामी अवन्तिसुन्दरी कथा। माता सुशीला पत्नी रसिकवती भार्या नाम किं रसिकवती पौत्र वीरदत्ता गौरी प्रपौत्र दण्डी। ततश्च स्थान किं नासिक प्रदेशे अचलपुर।
तथा च धारानगरी अवन्तिसुन्दरी कथा राजाश्रय विष्णुवर्धन राज्ञः आश्रयः अनेन सम्प्राप्तः ततश्च सिंहविष्णु एतेषाम् एकैव कृतिः समुपलभ्यते किरातार्जुनीयमिति मम ध्वनिः श्रूयते यदा श्रूयते तदा सूचना प्रदातव्या हर्ष काल किं प्रथितं भो तो 590 इत्यतः 648 ईस्वी 606 ईस्वी में राज्याभिषेक यशोमती एवं प्रभाकर वर्धन अग्रज राज्यवर्धन श्री स्थान काव्य कुब्जम राजाश्रय स्वयं राजा कृतियां रत्नावली प्रदर्शिता मम ध्वनि श्रूयते आम् वरं सम्यक् न महोदय। सम्यक् नैव अस्ति तु अधुना सम्यक् अस्ति अधुना सम्यक् अस्ति सम्यक् तु कृतयः विचारिताः अस्माभिः यत् रत्नावली प्रदर्शिता नागानन्दे आम् अधुना सम्यक् श्रूयते कोलाहलः श्रूयते आम् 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 तत्र अन्यसामपि ध्वनिः श्रूयते आम् तु काल किं विद्यते एतेषां बाणभट्टानां तु सप्तमशताब्दी ईस्वी पूर्वार्ध वंशावली आम् परीक्षासु एतादृशः प्रश्नः दृश्यते तु वंशावली आदौ वश्च ततः कुबेर ततश्च पाशुपत अथपति चित्रभानु बाणभट्ट भूषणभट्ट इति बाणभट्टस्य पुत्रः कस्य माता राजदेवी बाणभट्टस्य मातुः नाम राजदेवी ततश्च स्थान शोणनदी आराभिहातः हर्षवर्धन इति राज्ञः राजाश्रयः अनेन सम्प्राप्तः एतेषां कृतयः कादम्बरी इति कथा हर्षचरितम् इति आख्यायिका चण्डी शतकं मुकुटताडिकम् इति नाटकं तथा च पार्वती परिणय इति नाटकम् एतेषाम् उपाधिविषये किं विचारितं महानयं भुजङ्गः इति केन प्रदत्तं वश्यवाणी कविचक्रवर्ती हर्षवर्धन महानयं भुजङ्ग इति हर्षेण प्रदत्तं ततश्च वश्यवाणी कविचक्रवर्ती इत्यपि हर्षवर्धनेन प्रदत्तं ततश्च बाणस्तु पञ्चाननः इत्यपि तेनैव श्रीचन्द्रादेव बाणस्तु पञ्चाननः जयदेव वाणी बाणो बभूव गोवर्धनाचार्यः बाणः कवीनां चक्रवर्ती शोड्डल रीति पाञ्चाली एतेषां रीतिः पाञ्चाली रीतिः विद्यते